श्रीमद्भागवत माहात्म्यं कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे पृथासुतम्। अथ प्रथमोऽध्यायः। सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयं नुमः। यं प्रव्रजन्तम् अनुपेतम् अपेत्य कृत्यं द्वैपायनो विरहकातर आजुहाव। पुत्रेति तन्मयतया तरवो अभिनेदुः तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे सूतमासीनम् अभिवाद्य महामतिं कथामृतरसास्वाद कुशलः शौनको अब्रवीत्। शौनक उवाच अज्ञानध्वान्तविद्वंस कोटिसूर्यसमप्रभ सूत आख्याहि कथासारं मम कर्णरसायनं। भक्तिज्ञानविरागाप्तः विवेको वर्धते महान् मायामोहनिरासश्च वैष्णवैः क्रियते कथम्। इह घोरे खलौ प्रायः जीवश्च आसुरतां गतः क्लेश आक्रान्तस्य तस्यैव शोधने किं परायणम्। श्रेयसां यद्भवेत् श्रेयः पावनानां च पावनं कृष्णप्राप्तिकरं शश्वत् साधनं तद्वद अधुना। चिन्तामणिः लोकसुखं सुरद्रुः स्वर्गसम्पदं प्रयच्छति गुरुः प्रीतः वैकुण्ठं योगिदुर्लभं। सूत उवाच प्रीतिः शौनकचित्ते ते हि अथो वच्मि विचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं भक्तियोगवर्धनं यच्च कृष्णसन्तोषहेतुकं तदहं ते अभिदास्यामि सावधानतया शृणु। कालव्याळमुखग्रास त्रास निर्नाशहेतवे श्रीमद्भागवतं शास्त्रं कलौ क्षीरेण भाषितम्। एतस्माद् अपरं किञ्चित् मनःशुद्ध्यै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परीक्षिते कथां वक्तुं सभायां संस्थिते शुके सुधाकुम्भं गृहीत्वा एव देवाः तत्र समागमन्। शुकं नत्वा वदन् सर्वे स्वकार्यकुशलाः सुराः कथासुधां प्रयच्छस्व गृहीत्वा एव सुधाम् इमाम्। एवं विनिमये जाते सुधा राज्ञा प्रपीयतां प्रपास्यामो वयं सर्वे श्रीमद्भागवत अमृतं। क्व सुधा क्व कथा लोके क्व काचः क्व मणिः महान् ब्रह्मरातो विचार्य एवं तदा देवान् जहासः। अभक्तान् तांश्च विज्ञाय न ददौ स कथामृतं। श्रीमद्भागवती वार्ता सुराणाम् अपि दुर्लभा। राज्ञः मोक्षं तथा वीक्ष्य पुरा दातापि विस्मितः सत्यलोके तुलां बद्ध्वा तोलयत् साधनानि अजः। लघूनि अन्यानि जातानि गौरवेण इदं महत्। तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः मेनिरे भगवद्रूपं शास्त्रं भागवतं कलौ पठनात् श्रवणात् सद्यः वैकुण्ठफलदायकं। सप्त अहेन श्रुतं चैतत् सर्वथा मुक्तिदायकं सनकाद्यैः पुरा प्रोक्तं नारदाय दयापरैः। यद्यपि ब्रह्मसम्बन्धात् श्रुतं एतत् सुरर्षिणा सप्ताहश्रवणविधिः कुमारैः तस्य भाषितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्य अस्थिरस्य च विधिश्रवे कुतः प्रीतिः संयोगः कुत्र तैः सह। सूत उवाच अत्र ते कीर्तयिष्यामि भक्तियुक्तं कथानकं शुकेन मम यत्प्रोक्तं रहः शिष्यं विचार्य च। एकदा हि विशालायां चत्वार ऋषयो अमलाः सत्सङ्गार्थं समायाताः ददृशुः तत्र नारदं।
कुमारा ऊचुः कथं ब्रह्मन् दीनमुखः कुतश्चिन्तातुरो भवान् त्वरितं गम्यते कुत्र कुतश्च आगमनं तव इदानीं शून्यचित्तोऽसि गतवित्तः यथा जनः तव इदं मुक्तसङ्गस्य न उचितं वदकारणं नारद उवाच अहं तु पृथ्वीं यातः ज्ञात्वा सर्वोत्तमाम् इति पुष्करं च प्रयागं च काशीं गोदावरीं तथा हरिक्षेत्रं कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमादिषु तीर्थेषु भ्रममाण इतस्ततः न अपश्यं कुत्रचित् शर्म मनस्सन्तोषकारकं कलिना अधर्ममित्रेण धरा इयं बाधिता अधुना सत्यं नास्ति तपःशौचं दयाधानं न विद्यते उदरं बरिणः जीवाः वराकाः कूटभाषिणः मन्दाः सुमन्दमतयः मन्दभाग्याः हि उपद्रुताः पाखण्डनिरताः सन्तः विरक्ताः सपरिग्रहाः तरुणी प्रभूता गेहे शालको बुद्धिदायकः कन्या विक्रीणः लोभात् दम्पतीनां च कल्कनम् आश्रमाः यवनैः रुद्धाः तीर्थानि सरितस्तथा देवता आयतनानि अत्र दुष्टैः नष्टानि भूरिशः न योगी नैव सिद्धो वा न ज्ञानी सत्क्रियो नरः दाव अनलेन अद्य साधनं भस्मतां गतम् अट्टशूला जनपदाः शिवशूला द्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलौ इह एवं पश्यन् कलेः दोषान् पर्यटन् अवनीम् अहं यामुनं तटम् आपन्नः यत्र लीलाहरेरभूत् तत्र आश्चर्यं मया दृष्टं श्रूयतां तन्मुनीश्वराः एका तु तरुणी तत्र निषण्णा खिन्नमानसा वृद्धौ द्वौ पतितौ पार्श्वे निःश्वसन्तौ अचेतनौ शुश्रूषन्ति प्रबोधन्ति रुदति च तयोः पुरः दशदिक्षु निरीक्षन्ति रक्षितारं निजं वपुः विज्यमाना शतस्त्रीभिः बोध्यमाना मुहुर्मुहुः दृष्ट्वा दूरात् गतः सोऽहं कौतुकेन तत् अन्तिकं मां दृष्ट्वा च उत्थिता बाला विह्वला च अब्रवीत् वचः बाला उवाच भो साधो क्षणं तिष्ठ मच्चिन्तामपि नाशय दर्शनं तव लोकस्य सर्वथा अगहरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेद् भूरि भवतः दर्शनं तदा नारद उवाच कासी त्वं कौ इमौ च इमा नार्यः काः पद्मलोचनाः वेददेवी सविस्तारं स्वस्य दुःखस्य कारणं बाला उवाच अहं भक्तिरिति ख्याता इमौ मे तनयौ मथौ ज्ञानवैराग्यनामानौ कालयोगेन जर्जरौ गङ्गाद्याः सरितश्च इमाः मत्सेवार्थं समागताः तथापि न च मे श्रेयः सेवितायाः सुरैरपि इदानीं शृणु मद्वार्तां चित्तः त्वं तपोधन वार्ता मे विततापि अस्ति तां श्रुत्वा सुखमावह उत्पन्ना द्रविडे सा अहं वृद्धिं कर्णाटके गता क्वचित् महाराष्ट्रे गुर्जरे जीर्णतां गता तत्र घोरकलेः योगात् पाखण्डैः खण्डित अङ्गका दुर्बला अहं चिरं याथा पुत्राभ्यां सहमन्दतां वृन्दावनं पुनः प्राप्य नवीना इव सुरूपिणी जाता अहं युवती सम्यक् प्रेष्ठरूपा तु साम्प्रतम् इमौ तु शयितौ अत्र सुतौ मे क्लिश्यतश्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जरटत्वं समायातौ तेन दुःखेन दुःखिता सा अहं तु तरुणी कस्मात् सुतौ वृद्धौ इमौ कुतः
त्रयाणां सहचारित्वात् वैपरीत्यं कुतः स्थितं घटते जरता माता तरुणौ तनयौ इति अतः शोचामि स आत्मानं विस्मयाविष्टमानसां वद योगनिधे धीमन् कारणं च अत्र किं भवेत् नारद उवाच ज्ञानेन आत्मनि पश्यामि सर्वमेतत्तव अनगे न विषादः त्वया कार्यः हरिः शं ते करिष्यति सूत उवाच क्षणमात्रेण तत् ज्ञात्वा वाक्यमुच्चे मुनीश्वरः नारद उवाच शृणुष्व अवहिता भाले युगो अयं दारुणः कलिः तेन लुप्तः सदाचारः योगमार्गः तपांसि च जना अगासुरायन्ते शाठ्य दुष्कर्मकारिणः इह सन्तः विषीदन्ति प्रहृष्यन्ति हि असाधवः दत्ते धैर्यं तु यो धीमान् स धीरः पण्डितः अथवा अस्पृश्यान् अवलोक्य इयं शेषभारकरी धरा वर्षे वर्षे क्रमाज्जाता मङ्गलं नापि दृश्यते न त्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षित अनुराग अन्धैः जर्जरत्वेन संस्थिता वृन्दावनस्य संयोगात् पुनस्त्वं तरुणी नवा धन्यं वृन्दावनं तेन भक्तिः नृत्यति यत्र च अत्र इमो ग्राहक अभावात् न जरामपि मुञ्चतः किञ्चित् आत्मसुखेन इह प्रसुप्तिः मन्यते अनयोः भक्तिरुवाच कथं परीक्षिता राज्ञा स्थापितो हि अशुचिः कलिः प्रवृत्ते तु कलौ सर्वसारः कुत्र गतो महान् करुणापरेण हरिणापि अधर्मः कथम् ईक्ष्यते इमं मे संशयं छिन्दि त्वद्वाचा सुखितास्मि अहं नारद उवाच यदि पृष्टः त्वया भाले प्रेमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कश्मलं ते गमिष्यति यदा मुकुन्दो भगवान् क्ष्मां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिः आयातः सर्वसाधनबाधकः दृष्टो दिग्विजये राज्ञा दीनवच्छरणं गतः न मया मारणीयो अयं सारंग इव सारभुक् यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् खलौ केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत्सारनीरसं विष्णुरातः स्थापितवान् कलिजानां सुखाय च कुकर्म आचरणात् सारः सर्वतो निर्गतो अधुना पदार्थाः संस्थिता भूमौ बीजहीनाः तुषायतां विप्रैः भागवती वार्ता गेहे गेहे जने जने कारिता खणलोभेन कथासारः ततो गतः अत्युग्रभूरिकर्माणः नास्तिकाः रौरवाजनाः ते अपि तिष्ठन्ति तीर्थेषु तीर्थसारः ततो गतः कामक्रोधमहालोभ तृष्णा व्याकुलचेतसः ते अपि तिष्ठन्ति तपसि तपस्सारः ततो गतः मनश्च अजयात् लोभात् दम्भात् पाखण्डसंश्रयात् शास्त्र अनभ्यासनाच्चैव ध्यानयोगफलं गतं पण्डितास्तु कलत्रेण रमन्ते महिषा इव पुत्रस्य उत्पादने दक्षाः अदक्षाः मुक्तिसाधने न हि वैष्णवता कुत्र सम्प्रदाय पुरस्सरा एवं प्रलयतां प्राप्तः वस्तुसारः स्थले स्थले अयं तु युगधर्मो हि वर्तते कस्य दूषणम् अतस्तु पुण्डरीकाक्षः सहते निकटे स्थितः सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिः ऊचे वचो भूयः श्रूयतां तच्च शौनक
भक्तिरुवाच सुरश्रे त्वं हि धन्यो असि मद्भाग्येन समागतः साधूनां दर्शनं लोके सर्वसिद्धिकरं परं जयति जगति मायां यस्य कायादवः ते वचनरचनमेकं केवलं च आकलय्य ध्रुवपदमपि यातः यत्कृपातो ध्रुवो अयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिनारदसमायोग नाम प्रथमोऽध्यायः। श्रीहरये नमः। द्वितीयोऽध्यायः वृथा खेदयसे भाले अहो चिन्तातुरा कथं श्रीकृष्णचरण अम्बोजं स्मर दुःखं गमिष्यति द्रौपदी च परित्राता येन कौरवकश्मलात् पालिता गोपसुन्दर्यः स कृष्णः क्वापि नो गतः त्वं तु भक्तिः प्रिया तस्य सततं प्राणतो अधिका त्वया आहूतस्तु भगवान् याति नीचगृहेष्वपि सख्यादि त्रियुगे बोध वैराग्यौ मुक्तिसाधकौ कलौ तु केवला भक्तिः ब्रह्मसायुज्यकारिणी इति निश्चित्य चिद्रूपः सद्रूपां त्वां ससर्जः परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभाम् बद्ध्वा अञ्जलिं त्वया पृष्ठं किं करोमि इति च एकदा त्वां तदा आज्ञापयत् कृष्णः मद्भक्तान् पोषय इति च अङ्गीकृतं त्वया तद्वै प्रसन्नो अभूत् हरिस्तदा मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकौ इमौ पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च भूमौ भक्तविपोषाय छायारूपं त्वया कृतं मुक्तिज्ञानं विरक्तिं च सह कृत्वा गता भुवि कृतादिद्वापरस्य अन्तं महानन्देन संस्थिता खलौ मुक्तिः क्षयं प्राप्ता पाखण्ड आमयपीडिता त्वदाज्ञया गता शीघ्रं वैकुण्ठं पुनरेव सा स्मृता त्वयापि च अत्रैव मुक्तिरायाति याति च पुत्रीकृत्य त्वया इमौ च पार्श्वे स्वस्य एव रक्षितौ उपेक्षातः कलौ मन्दौ वृद्धौ जातौ सुतौ तव तथापि चिन्तां मुञ्चत्वम् उपायं चिन्तयामि अहं कलिना सदृशः कोऽपि युगो नास्ति वरानने तस्मिन् त्वां स्थापयिष्यामि गेहे गेहे जने जने अन्यधर्मान् पुरस्कृत्य महा उत्सवान् तदा न अहं हरेः दासः लोके त्वां न प्रवर्तये त्वद् अन्विताश्च ये जीवाः भविष्यन्ति कलौ इह पापिनो अपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं येषां चित्ते वसेद्भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्ने अपि अमलमूर्तयः न प्रेतो न पिशाचो वा राक्षसो वा असुरोऽपि वा भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुः भवेत् न तपोभिः न वेदैश्च न ज्ञानेन अपि कर्मणा हरिर्हि साध्यते भक्त्या प्रमाणं तत्र गोपिकाः नॄणां जन्मसहस्रेण भक्तौ प्रीतिर्हि जायते खलौ भक्तिः भक्त्या कृष्णपुरस्थितः भक्तिद्रोहकरा ये च ते सीदन्ति जगत्त्रये दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः अलं मृतैः अलं तीर्थैः अलं योगैः अलं मकैः अलं ज्ञानकथालापैः भक्तिः एक एव मुक्तिदा सूत उवाच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्य सा सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत् भक्तिरुवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचित् विमुञ्चामि चित्ते स्थास्यामि सर्वदा कृपालुना त्वया साधो मद्बाधाद्वंसिता क्षणात् पुत्रयोश्चेतना नास्ति ततो बोधय सूत उवाच तस्या वचः समाकर्ण्य कारुण्यं नारदो गतः तयोः बोधनम् आरेभे कराग्रेण विमर्दयन्
मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं रे वैराग्यप्रबुध्यतां वेदवेदान्तघोषैश्च गीतापाठैः मुहुर्मुहुः बोध्यमानौ तदा तेन कथञ्चित् च उत्थितौ बलात् नेत्रैः अनवलोकन्तौ जृम्बन्तौ स आलसौ उभौ पालितौ प्रायः शुष्ककाष्ठसमाङ्गकौ शुक्षामौ तौ निरीक्ष्य एव पुनः स्वापपरायणौ ऋषिश्चिन्तापरो जातः किं विधेयं मया इति च अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन् इति गोविन्दं स्मारयामास भार्गव व्योमवाणी तदैव अभूत् मा ऋषे खिद्यतामिति उद्यमः सफलस्ते अयं भविष्यति न संशयः एतदर्थं तु सत्कर्म सुरर्षे त्वं समाचर तत्ते कर्म अभिदास्यन्ति साधवः साधुभूषणाः सत्कर्मणि कृते तस्मिन् स निद्रा वृद्धता अनयोः गमिष्यति क्षणात् भक्तिः सर्वतः प्रसरिष्यति इति आकाशवच स्पष्टं तत्सर्वैः अपि विश्रुतं नारदो विस्मयं लेभे न इदं ज्ञातम् इति ब्रुवन् नारद उवाच अनया आकाशवाण्यापि गोप्यत्वेन निरूपितं किं वा तत्साधनं कार्यं येन कार्यं भवेत् तयोः क्व भविष्यन्ति सन्तस्ते कथं दास्यन्ति साधनं मया अत्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया सूत उवाच तत्र द्वौ अपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं विनिष्क्रम्य पृच्छन् मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वैः किञ्चित् निश्चित्य न उच्यते असाध्यं केचन प्रोचुः दुर्ज्ञेयम् इति च अपरे मूकीभूताः तथा अन्ये तु कियन्तस्तु पलायिताः हाहाकारो महानासीत् त्रैलोक्ये विस्मयावहः वेदवेदान्तघोषैश्च गीतापाठैः विबोधितं भक्तिज्ञानविरागाणां न उदतिष्ठत्रिकं यदा उपायो न अपरो अस्ति इति कर्णे अजपञ्जनाः योगिना नारदेन अपि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुम् इतरैः इह मानुषैः एवं ऋषिगणैः पृष्टैः निर्णीय उक्तं दुरासदं ततश्चिन्तातुरसो अथ बदरी वनमागतः तपश्चरामि च अत्र इति तदर्थं कृतनिश्चयः तावद्ददर्श पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासान् उवाच मुनिसत्तमः नारद उवाच इदानीं भूरिभाग्येन भवद्भिः सङ्गमो अभवत् कुमारा ब्रुवतां शीघ्रं कृपां कृत्वा मम उपरि भवन्तः योगिनः सर्वे बुद्धिमन्तः बहुश्रुताः पञ्चहायनसंयुक्ताः पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलयाः हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः कथामात्रैकजीविनः हरिक्षरणमेवं हि नित्यं येषां मुखे वचः अथ कालसमाधिष्ठा जरायुष्मान् न बाधते येषां भ्रूभङ्गमात्रेण द्वारपालौ हरेः पुरा भूमौ निपतितौ सद्यः यत्कृपातः पुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवतामिह अनुग्रहस्तु कर्तव्यः मयि दीने दयापरे अशरीरगिरोक्तं यत् तत्किं साधनमुच्यताम् अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरं भक्तिज्ञानविरागाणां सुखम् उत्पद्यते कथं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारा ऊचुः मा चिन्तां कुरु देवर्षे हर्षं चित्ते समावह उपायः सुखसाध्यो अत्र वर्तते पूर्व एव हि अहो नारदधन्योऽसि विरक्तानां शिरोमणिः सदा श्रीकृष्णदासानाम् अग्रणीः योगभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थम् अनुवर्तिनः घटते कृष्णदासस्य भक्तेः संस्थापना सदा ऋषिभिः बहवो लोके
लोके पन्थान प्रकटीकृताः श्रमसाध्याश्च ते सर्वे प्रायः स्वर्गफलप्रदाः वैकुण्ठसाधकः पन्थाः स तु गोप्यः हि वर्तते तस्य उपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत्पुरा तद् उच्यते शृणुष्व अद्य स्थिरचित्तः प्रसन्नदीः द्रव्ययज्ञास्तपोयज्ञाः योगयज्ञास्तथा परे स्वाध्यायज्ञानयज्ञाश्च ते तु कर्मविसूचकाः सत्कर्मसूचकः नूनं ज्ञानयज्ञः स्मृतो बुधैः श्रीमद्भागवत आलापः स तु गीतः शुकादिभिः भक्तिज्ञानविरागाणां तद्घोषेण बलं महत् व्रजिष्यति द्वयोः कष्टं सुखं भक्तेः भविष्यति प्रलयं हि गमिष्यन्ति श्रीमद्भागवतध्वनेः कलेर्दोषाः इमे सर्वे सिंहशब्दात् वृथा इव ज्ञानवैराग्यसंयुक्ताः भक्तिः प्रेमरसावः प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति नारद उवाच वेदवेदान्तघोषैश्च गीतापाठैः प्रबोधितं भक्तिज्ञानविरागाणां न उदतिष्ठत्रिकं यदा श्रीमद्भागवत आलापात् कथं बोधं येष्यति तत्कथासु वेदार्थः श्लोके श्लोके पदे पदे चिन्तन्तु संशयं हि एनं भवन्तः अमोघदर्शनाः विलम्बो न अत्र कर्तव्यः शरणागतवत्सलाः कुमारावूचुः वेद उपनिषदां सारात् जाता भागवती कथा अत्युत्तमा तथो भाति पृथक्भूता फलाकृतिः आमूल अग्रं रसस्तिष्ठन् आस्ते न स्वाध्यते यथा स भूयः सम्पृथक्भूतः फले विश्वमनोहरः यथा दुग्धे स्थितं सर्पिः न स्वाधाय उपकल्पते पृथक्भूतं हि तद्गव्यं देवानां रसवर्धनम् इक्षूणामपि मध्यान्तं शर्करा व्याप्य तिष्ठति पृथक्भूता च सामिष्ठा तथा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदान्तवेद सुस्नाते गीताया अपि कर्तरि परितापवती व्यासे मुह्यति अज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसमन्वितं तदीयश्रवणात् सद्यः निर्बाधो बादरायणः तत्र ते विस्मयज्ञेन यतः प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनं नारद उवाच यद्दर्शनं च विनिहन्ति अशुभानि सद्यः श्रेयः तनोति भवदुःखदवार्दितानां निःशेषमुपगीत कथा एकपानाः प्रेमप्रकाशकृतये शरणं गतो अस्मि भाग्योदयेन बहुजन्मसमर्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृत मोहमदान्धकार नाशं विदाय हि तदा उदयते विवेकः इति श्रीमद्पद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम द्वितीयोऽध्यायः। अथ तृतीयोऽध्यायः। नारद उवाच ज्ञानयज्ञं करिष्यामि शुकशास्त्रकथा उज्ज्वलं भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः कुत्र कार्यो मया यज्ञः स्थलं तद् वाच्यतामिह महिमा शुकशास्त्रस्य वक्तव्यः वेदपारगैः कियद्भिः दिवसैः श्राव्या श्रीमद्भागवती कथा को विधिः तत्र कर्तव्यः मम इदं ब्रुवताम् इतः कुमारावूचुः शृणु नारद वक्ष्यामः विनम्राय विवेकिने गङ्गाद्वारसमीपे तु तटम् आनन्दनामकं नाना ऋषिगणैः जुष्टं देवसिद्धनिषेवितं नानातरुलताकीर्णं नवकोमलवालुकं रम्यम् एकान्तदेशस्थं हेम पद्मसुसौरभं यत्समीपस्थजीवानां वैरं चेतसि न स्थितम्
ज्ञानयज्ञः त्वया तत्र कर्तव्यो हि अप्रयत्नतः अपूर्वरसरूपा च कथा तत्र भविष्यति पुरस्तं निर्बलं चैव जराजीर्णकळेवरं तद्वयं च पुरस्कृत्य भक्तिः तत्र आगमिष्यति यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत् कथा शब्दं समाकर्ण्य तत् त्रिखं तरुणायते सूत उवाच एवमुक्त्वा कुमाराः ते नारदेन समं ततः गङ्गातटं समाजग्मुः कथापानाय सत्वराः यदा याताः तटं ते तु तदा कोलाहलो अपि अभूत् भूर्लोके देवलोके च ब्रह्मलोके तथैव च श्रीभागवतपीयूष पानाय रसलम्पटाः धावन्तः अप्याययुः सर्वे प्रथमं ये च वैष्णवाः भृगुर्वसिष्ठश्चवनश्च गौतमः मेधातिथिः देवलदेवरातौ रामस्तथा गादिसुतश्च शाकलः मृकण्डुपुत्र अत्रिज पिप्पलादाः योगेश्वरो व्यासपराशरौ च छायाशुकः जाजली जन्नुमुख्याः सर्वे अपि अमीमुनिगणाः सखपुत्रशिष्याः स्वस्त्रीभिः आययुः अतिप्रणयेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रास्तन्त्रासमूर्तयः दश सप्तपुराणानि षट्शास्त्राणि तथा आययुः गङ्गाद्याः सरितस्तत्र पुष्करादि सरांसि च क्षेत्राणि च दिशः सर्वा दण्डकादिवनानि च नागादयः ययुः तत्र देवगन्धर्वदानवाः गुरुत्वा तत्र न आयातान् भृगुः सम्बोध्य च आनयत् दीक्षिता नारदेन अथ दत्तम् आसनम् उत्तमं कुमाराः वन्दिताः सर्वैः निषेधुः कृष्णतत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनः ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदस्थितः एकभागे ऋषिगणाः तद् अन्यत्र दिवौकसः वेद उपनिषदो अन्यत्र तीर्थानि अत्र स्त्रियो अन्यतः जयशब्दः नमःशब्दः शङ्खशब्दस्तथैव च चूर्णलाजाप्रसूनानां निक्षेपः सुमहानभूत् विमानानि समारुह्य कियन्तः देवनायकाः कल्पवृक्षप्रसूनैः तान् सर्वान् तत्र समाकिरन् सूत उवाच एवं तेषु एकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यम् ऊचिरे स्पष्टं नारदाय महात्मने कुमारा ऊचुः अथ ते वर्ण्यते अस्माभिः महिमा शुकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिः करतले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्या श्रवणमात्रेण हरिः चित्तं समाश्रयेत् ग्रन्थो 18 सहस्रः 12 स्कन्धसंहितः परीक्षित शुकसंवादः शृणु भागवतं च तत् तावत् संसारचक्रे अस्मिन् भ्रमते अज्ञानतः पुमान् यावत् कर्णगता नास्ति शुकशास्त्रकथाक्षणं किं श्रुतैः बहुभिः शास्त्रैः पुराणैश्च भ्रम आवहैः एकं भागवतं शास्त्रं मुक्तिदानेन गर्जति कथा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वसतां पापनाशनम् अश्वमेधसहस्राणि वाजपेयशतानि च शुकशास्त्रकथायाश्च कलां न अर्हन्ति षोडशी तावत् पापानि देहे अस्मिन् निवसन्ति तपोधनाः यावत् न श्रूयते सम्यक् श्रीमद्भागवतं नरैः न गङ्गा न गया काशी पुष्करं न प्रयागकं शुकशास्त्रकथायाश्च फलेन समतां नयेत् श्लोक अर्धं श्लोकपादं वा नित्यं भागवत उद्भवं पठस्व स्वमुखेन एव यदि इच्छसि परां गतिं वेदादिः वेदमाता च पौरुषं सूक्तमेव च
त्रयी भागवतं चैव द्वादशाक्षर एव च द्वादशात्मा प्रयागश्च कालसंवत्सरात्मकः ब्राह्मणाश्च अग्निहोत्रं च सुरभिः द्वादशी तथा तुलसी च वसन्तश्च पुरुषोत्तम एव च एतेषां तत्त्वतः प्राज्ञैः न पृथक् भाव इष्यते यश्च भागवतं शास्त्रं वाचयेद् अर्थतः अनिशं जन्मकोटिकृतं पापं नश्यते न अत्र संशयः श्लोक अर्धं श्लोकपादं वा पठेद् भागवतं च यः नित्यं पुण्यम् अवाप्नोति राजसूय अश्वमेधयोः उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम् अन्तकाले तु येन एव श्रूयते शुकशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठं गोविन्दो अपि प्रयच्छति हेमसिंहयुषं च एतत् वैष्णवाय ददाति च कृष्णेन सह सायुज्यं स पुमान् लभते ध्रुवम् आजन्ममात्रमपि येन शठेन किञ्चित् चित्तं विदाय शुकशास्त्रकथानपीतां चाण्डालवच्च करवत् बत तेन नीतं मिथ्यास्वजन्म जननी जनिदुःखभाजां जीवन् शवः निगतितः स तु पापकर्मा येन श्रुतं शुककथावचनं न किञ्चित् दिक्तं नरं पशुसमं भुवि सभाररूपम् एवं वदन्ति दिवि देव समाजमुख्याः दुर्लभा एव कथालोके श्रीमद्भागवत उद्भवा कोटिजन्मसमुत्थेन पुण्येन एव तु लभ्यते तेन योगनिधेब्धीमन् श्रोतव्या सा प्रयत्नतः दिनानां नियमः नास्ति सर्वदा श्रवणं मथम् सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मथम् अशक्यत्वात् खलौ बोध्यः विशेषो अत्र शुक आज्ञया मनोवृत्तिजयश्च एव नियम आचरणं तथा दीक्षा कर्तुम् अशक्यत्वात् सप्ताहश्रवणं मथं श्रद्धातः श्रवणे नित्यं मागे तावद् हि यत्फलं तत्फलं शुकदेवेन सप्ताहश्रवणे कृतं मनसश्च अजयात् रोगात् पुंसां चैव आयुषक्षयात् कलेः दोषबहुत्वाच्च सप्ताहश्रवणं मथं यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताहश्रवणे लभेत् यज्ञाद् गर्जति सप्ताहः सप्ताहो गर्जति व्रतात् तपसो गर्जति उच्चैः तीर्थात् नित्यं हि गर्जति योगात् गर्जति सप्ताहः ध्यानात् ज्ञानात् च गर्जति किं ब्रूमः गर्जनं तस्य रे गर्जति शौनक उवाच स आश्चर्यमेतत् कथितं कथानकं ज्ञानादिधर्मान् विगणय्य साम्प्रतं निःश्रेयसे भागवतं पुराणं जातं कुतो योगवित् आदिसूचकं सूत उवाच यदा कृष्णो धरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्यापि उद्धवो वाक्यमब्रवीत् उद्धव उवाच त्वं तु यास्यसि गोविन्द भक्तकार्यं विदाय च मच्चित्ते महती चिन्ता तां श्रुत्वा सुखमावह आगतो अयं कलिः घोरः भविष्यन्ति पुनः कलाः तत्सङ्गेन एव सन्तो अपि गमिष्यन्ति उग्रतां यदा तदा भारवी भूमिः गोरूपा इयं कम् आश्रयेत् तदा भारवती भूमिः गोरूपा इयं कम् आश्रयेत् अन्यो न दृश्यते त्राता त्वत्तः कमललोचन अतः सत्सु दयां कृत्वा भक्तवत्सल माव्रज भक्तार्थं सगुणो जातः निराकारोऽपि चिन्मयः त्वद्वियोगेन ते भक्ताः कथं स्थास्यन्ति भूतले निर्गुण उपासेन कष्टम् अतः किञ्चित् विचारय इति उद्धववच श्रुत्वा प्रभासे
अचिन्तयत् हरिः भक्त अवलम्बनार्थाय किं विधेयं मया इति च स्वकीयं यद्भवेत् तेजः तच्च भागवते अददात् तिरोधाय प्रविष्टो अयं श्रीमद्भागवत अर्णवं तेन इयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः स्वे सेवनात् श्रवणात् पाठात् दर्शनात् पापनाशिनी सप्ताहश्रवणं तेन सर्वेभ्यः अपि अधिकं कृतं साधनानि तिरस्कृत्य खलौ धर्मो अयमीरितः दुःखदारिद्र्य दौर्भाग्य पाप प्रक्षालनाय च कामक्रोधजयार्थं हि खलौ धर्मो अयमीरितः अन्यथा वैष्णवी माया देवैरपि सुदुस्त्यजा कथं त्याज्या भवेत् पुंभिः सप्ताहो अतः प्रकीर्तितः सूत उवाच एवं नगाः श्रवण उरुधर्मे प्रकाश्यमाने ऋषिभिः सभायाम् आश्चर्यमेकं समभूत् तदानीं तदुच्यते संशृणु शौनकत्वं भक्तिस्तुतौ तौ तरुणौ गृहीत्वा प्रेम एकरूपा सहसा आविरासीत् श्रीकृष्ण गोविन्द हरे मुरारे नाथेति नामानि मुहुर्वदन्ति तां च आगतां भागवत अर्थभूषां सुचारुवेषां ददृशुः सदस्याः कथं प्रविष्टा कथमागता इयं मध्ये मुनीनां इति तर्कयन्तः ऊचुकुमाराः वचनं तदानीं कथा अर्थतः निष्पतित अधुना इयम् एवं गिरः साससुता निशम्य सनत्कुमारं निजगादनम्रा भक्तिरुवाच भवद्भिः अद्यैव कृतास्मि पुष्टा कलिप्रणष्टापि कथारसेन क्व अहं तु तिष्ठामि अधुना ब्रुवन्तु ब्राह्माः इदं तां गिरमुचिरेते भक्तेषु गोविन्दस्वरूपकर्त्री प्रेम एकदर्त्री भवरोगहन्त्री सात्वं च तिष्ठस्व सुधैर्यसंश्रया निरन्तरं वैष्णवं मानसानि ततो अपि दोषाः कलिजायिमे त्वां द्रष्टुं न शक्ताः प्रभवो अपि लोके एवं तदाज्ञा अवसरे अपि भक्तिः तदा निषण्णा हरिदासचित्ते सकलभुवनमध्ये निर्धनास्ते अपि धन्याः निवसति हृदि येषां श्रीहरेः भक्तिरेका हरिरपि निजलोकं सर्वथा अतो विहाय प्रविशति हृदि तेषां भक्तिसूत्र उपनद्दः भ्रूमो अद्यते किमधिकं महिमानमेव ब्रह्मात्मकस्य भुवि भागवत अभिधस्य यत्संश्रयात् निगदिते लभते सुवक्ताः श्रोतापि कृष्णसमताम् अलम् अन्यधर्मैः इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये भक्तिकष्टनिवर्तनं नाम तृतीयोऽध्यायः। श्रीहरये नमः। अथ चतुर्थोऽध्यायः। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिम् अलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः काञ्चीकलापरुचिरः लसन्मुकुटकुण्डलः त्रिभङ्गललितश्च ललितः चारुकौस्तुभेन विराजितः कोटिमन्मथलावण्यः हरिचन्दनचर्चितः परमानन्दचिन्मूर्तिः मधुरः मुरलीधरः आविवेश स्वभक्तानां हृदयानि अमलानि च वैकुण्ठवासिनो ये च वैष्णवाः उद्धवादयः तत्कथाश्रवणार्थं ते गूढरूपेण संस्थिताः तदा जय जय अरावः रसपुष्टिः अलौकिकी चूर्णप्रसूनवृष्टिश्च मुहुः शङ्करवो अपि अभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मया अवस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्यो अद्य विलोकितो मया मूढाशटाः ये पशुपक्षिणो अत्र सर्वे अपि निष्पापतमा भवन्ति अतो नृलोकेन नु नास्ति किञ्चित् चित्तस्य शोधाय कलौ पवित्रम् अगौगविध्वंसकरं तथैव कथा समां भुवि नास्ति च अन्यत् के विशुध्यन्ति वदन्तु मह्यं सप्ताहयज्ञेन कथामयेन कृपालुभिः लोकहितं विचार्य प्रकाशितः कोऽपि नवीनमार्गः
कुमारा ऊचुः ये मानवाः पापकृतः तु सर्वदा सदा दुराचाररताः विमार्गगाः क्रोध अग्निदग्धाः कुटिलाश्च कामिनः सप्ताहयज्ञेन कलौ पुनन्ति ते सत्येन हीनाः पितृमातृदूषकाः तृष्णाकुलाश्च आश्रमधर्मवर्जिताः एदाम्बिकाः मत्सरिणः अपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते पञ्च उग्रपापाः चलछद्मकारिणः क्रूराः पिशाचा इव निर्दयाश्च ये ब्रह्मस्वपुष्टाः व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते कायेन वाचा मनसापि पातकं नित्यं प्रकुर्वन्ति षटाः हठेन ये परस्वपुष्टाः मलिनाः दुराशयाः सप्ताहयज्ञेन कलौ पुनन्ति ते अत्र ते कीर्तयिष्यामि इतिहासं पुरातनं यश्रवणमात्रेण पापहानिः प्रजायते तुङ्गभद्रातटे पूर्वम् अभूत्पत्तनमुत्तमं यत्र वर्णाः स्वधर्मेण सत्यसत्कर्मतत्पराः आत्मदेवः पुरे तस्मिन् सर्ववेदविशारदः श्रोतस्मार्तेषु निष्णातः द्वितीय इव भास्करः भिक्षुकः वित्तवान् लोके तत्प्रिया दुन्दुली स्मृता स्ववाक्यस्थापिका नित्यं सुन्दरी सुकुल उद्भवा लोकवार्ता क्रूरा प्रायशः बहुजल्पिका शूरा च गृहकृत्येषु कृपणा कलहप्रिया एवं निवसतो प्रेम्णा दम्पत्योः रममाणयोः अर्थाः कामाः तयोरासन् सुखाय गृहादिकं पश्चाद्धर्माः सम् आरब्धाः ताभ्यां सन्तानहेतवे गो भूहिरण्य वासांसि दीनेभ्यो यच्छतः सदा धनार्दं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम् एकदा स द्विजः दुःखात् गृहं त्यक्त्वा वनं गतः मध्याह्ने तृषितः जातः तडागं समुपेयिवान् पीत्वा जलं निषण्णः तु प्रजा दुःखेन कर्षितः मुहूर्तादपि तत्रैव सन्यासी कश्चिदागतः दृष्ट्वा पीतजलं तं तु विप्रः यातस्तदन्तिकं नत्वा च पादयोः तस्य निश्वसन् संस्थितपुरः यतिरुवाच कथं रोदिषि विप्रत्वं खाते चिन्ता बलीयसी वद त्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं ब्राह्मण उवाच किं ब्रवीमि ऋषे दुःखं पूर्वपापेन सञ्चितं मदीयाः पूर्वजाः तोयं कवोष्णम् उपभुञ्जते मद्दत्तं नैव गृह्णन्ति प्रीत्या देवादिजातयः प्रजा दुःखेन शून्यो अहं प्राणां त्यक्तुम् इह आगतः दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं च अनपत्यस्य दिक्कुलं सन्ततिं विना पाल्यते या मया धेनुः सा वन्द्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि वन्द्या त्वमाश्रयेत् यत्फलं मद्गृह आयातं तच्च शीघ्रं विनश्यति निर्भाग्यस्य अनपत्यस्य किमतो जीवितेन मे इत्युक्त्वा स रुरोध उच्चैः तत्पार्श्वं दुःखपीडितः तदा तस्य यते हे चित्ते करुणा अभूत् गरीयसी तद्बाल अक्षरमालां च वाचयामास योगवान् सर्वं ज्ञात्वा यतिः पश्चात् विप्रम् ऊचे सविस्तरं यतिरुवाच मुञ्च अज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाध्य त्यज संसारवासनां शृणु विप्रमया ते अद्य प्रारब्धं तु विलोकितं सप्तजन्म अवधि तव पुत्रो नैव च सन्ततेः सगरः दुःखम् अवाप अङ्गपुरातता रे मुञ्च अद्य कुटुम्ब आशां सन्यासे सर्वथा सुखम् ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नोचेत् त्यजामि अहं प्राणान् त्वदग्रे शोकमूर्छितः पुत्रादिसुखहीनो अयं सन्यासः शुष्क एव हि गृहस्थः सरसः लोके पुत्रपौत्रसमन्वितः इति विप्र आग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः
चित्रकेतुः गतकष्टं विधिलेखविमार्जनात् न यास्यसि सुखं पुत्रात् यथा दैवहतो उद्यमः अतो हठेन युक्तोऽसि हि अर्तिनं किं वदामि अहम्। तस्य आग्रहं समालोक्य फलम् एकं स दत्तवान्। इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति। सत्यं शौचं दयादानम् एकभक्तं तु भोजनं। वर्ष अवधि स्त्रिया कार्यं तेन पुत्रो अतिनिर्मलः। एवमुक्त्वा ययौ योगी विप्रस्तु गृहमागतः। पत्न्या पाणौ फलं दत्त्वा स्वयं यातः तु कुत्रचित्। तरुणी कुटिला यस्य सखी अग्रे च रुरोधः। अहो चिन्ता मम उत्पन्ना फलं च अहं न भक्षये। फलभक्षेन गर्भः स्यात् गर्भेण उदरवृद्धिता। स्वल्पभक्षं ततो अशक्तिः गृहकार्यं कथं भवेत्। दैवात् दाठी व्रजेत् ग्रामे फलायेत् गर्भिणी कथं। शुकवत् निवसेत् गर्भस्थं कुक्षे कथम् उत्सृजेत्। तिर्यक्छेत् आगतः गर्भः तदा मे मरणं भवेत्। प्रसूतौ दारुणं दुःखं सुकुमारी कथं सहे। मन्दायां मयि सर्वस्वं ननान्दा संहरेत् तदा। सत्य शौचादिनियमः दुराराध्यः स दृश्यते। लालने पालने दुःखं प्रसूतायाश्च वर्तते। वन्द्या वा विधवा नारी सुखिनी च इति मे मतिः। एवं कुतर्कयोगेन तत्फलं नैव भक्षितं। पत्या पृष्टं फलं भुक्तं च इति तया ईरितम्। एकदा भगिनी तस्याः तद्गृहं स्वेच्छया आगता। तदग्रे कथितं सर्वं चिन्ता इयं महती हि मे। दुर्बला तेन दुःखेन हि अनुजे करवाणि किं। सा अब्रवीत् मम गर्भो अस्ति तं दास्यामि प्रसूतितः। तावत् कालं स गर्भा इव गुप्ता तिष्ठ गृहे सुखं। वित्तं त्वं मत्पतेः यच्च स ते दास्यति बालकं। षाण्मासिकः मृतो बाल इति लोको वदिष्यति। तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे। फलम् अर्पय देन्वै त्वं परीक्षार्थं तु साम्प्रतं। तत्तद् आचरितं सर्वं तथैव स्त्री स्वभावतः। अथ कालेन सा नारी प्रसूता बालकं तथा। आनीय जनकः बालं रहस्ये दुन्दुलीं ददौ। तया च कथितं भर्त्रे प्रसूतः सुखमर्भकः। लोकस्य सुखमुत्पन्नम् आत्मदेव प्रजा उदयात्। ददौ दानं द्विजादिभ्यः जातकर्मविदाय च। गीतवादित्र घोषो अभूत् द्वारे मङ्गलं बहु। तद्वारे मङ्गलं बहु। भर्तुः अग्रे अब्रवीत् वाक्यं स्तन्यं नास्ति कुचे मम। अन्यस्तन्येन निर्दुग्धा कथं पुष्णामि बालकं। मत्स्वसुश्च प्रसूताय मृतो बालस्तु वर्तते। ताम् आकार्य गृहे रक्ष सा ते अर्भं पोषयिष्यति। पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे। पुत्रस्य दुन्दुकारी इति नाम मात्र प्रतिष्ठितं। त्रिमासे निर्गते च अथ सा धेनुः सुषुवे अर्भकं। सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं। दृष्ट्वा प्रसन्नः विप्रस्तु संस्कारान् स्वयम् आददे। मत्वा आश्चर्यं जनाः सर्वे दिदृक्षार्थं समागताः। भाग्योदयो अधुना जातः आत्मदेवस्य पश्यत। धेन्वा बालः प्रसूतस्तु देवरूपी इति कौतुकं। न ज्ञातं तद् रहस्यं तु केनापि विधियोगतः। गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम च अकरोत्। कियत्कालेन तौ जातौ तरुणौ तनयौ उभौ। गोकर्णः पण्डितो ज्ञानी दुन्दुकारी महाकलः। स्नान शौच क्रियाहीनः दुर्भक्षी क्रोधवर्धितः। दुष्परिग्रहकर्ता च शवहस्तेन भोजनं। चौरः सर्वजनद्वेषी परवेश्म प्रदीपकः। लालनाय अर्भकान् धृत्वा सद्य कूपे न्यपातयत्। हिंसकः शस्त्रधारी च दीन अन्धानां प्रपीडकः। चाण्डाल अभिरतः नित्यं पाशहस्तः श्वसङ्गतः। तेन वेश्या
कुसङ्गेन पित्रयं वित्तं तु नाशितम् एकदा पितरौथाड्य पात्राणि स्वयमाहरत् तत्पिता कृपणः प्र उच्चैः धनहीनः रुरोधः वन्द्यत्वं तु समीचीनं कुपुत्रः दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणान् त्यजामि दुःखेन हा कष्टं मम संस्थितं तदानीं तु समागत्य गोकर्णः ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारः दुःखरूपी विमोहकः सुतः कस्य धनं कस्य स्नेहवान् ज्वलते अनिशं न च इन्द्रस्य सुखं किञ्चित् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेः एकान्तजीविनः मुञ्च अज्ञानं प्रजारूपं मोहतः नरके गतिः निपतिष्यति देहो अयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता अब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अन्धकूपे स्नेहपाशे बद्धः पङ्गुः अहं शठः कर्मणा पतितः नूनं मामुद्धर दयानिधे गोकर्ण उवाच देहे स्थित मांसरुधिर अभिमतिं त्यजत्वं जायासुतादिषु सदा ममतां विमुञ्च पश्य अनिशं जगत् इदं क्षणभङ्गनिष्ठं वैराग्यरागरसिकः भवभक्तिनिष्ठः धर्मं भजस्व सततं त्यजलोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णान् अन्यस्य दोषगुणचिन्तनम् आशु मुक्त्वा सेवाकथारसम् अहो नितरां पिबत्वम् एवं सुत उक्ति वशतो अपि गृहं विहाय यातो वनं स्थिरमतिः गतषष्टिवर्षः युक्तः हरेः अनुदिनं परिचर्यया असौ श्रीकृष्णमापनियतं दशमस्य पाठात् इति श्रीमद्पुराणे उत्तरखण्डे श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये विप्रमोक्षो नाम चतुर्थोऽध्यायः। श्रीहरये नमः। अथ पञ्चमोऽध्यायः। सूत उवाच पितरि उपरते तेन जननी ताडिता वृषं क्व वित्तं तिष्ठति ब्रूहि हरिष्ये लत्थया न चेत् इति तद्वाक्यसन्त्रासात् जनन्या पुत्रदुःखतः कूपे पातः कृतः रात्रौ तेन सा निधनं गता गोकर्णः तीर्थयात्रार्थं निर्गतः योगसंस्थितः न दुःखं न सुखं तस्य न वैरी नापि बान्धवः दुन्दुकारी गृहे अतिष्ठत् पञ्चपण्यवधूवृतः अत्युग्रः कर्मकर्ता च तत्पोषण विमूढधीः एकदा कुलटास्तास्तु भूषणानि अभिलिप्सवः तदर्थं निर्गतो गेहात् काम अन्धः मृत्युम् अस्मरन् यतस्ततश्च संहृत्य वित्तं वेश्म पुनर्गतः ताभ्यो अयच्छत् सुवस्त्राणि भूषणानि कियन्ति च बहुवित्तच्छयं दृष्ट्वा रात्रौ नार्यो व्यचारयन् चौर्यं करोति असौ नित्यम् अथो राजा गृहीष्यति वित्तं हृत्वा पुनश्च एनं मारिष्यति निश्चितम् अथो अर्थगुप्तये गूढम् अस्माभिः किं न हन्यते निहत्य एनं गृहीत्वा अर्थं यास्यामः यत्र कुत्रचित् इति ताः निश्चयं कृत्वा सुप्तं सम्बद्य रश्मिभिः पाशं कण्ठे निधाय अस्य तन्मृत्युम् उपचक्रमुः त्वरितं न ममार असौ चिन्तायुक्तः तदा अभवन् तप्त अंगारसमूहांश तन्मुखे हि विचिक्षिपुः अग्निज्वाला अधिदुःखेन व्याकुलः निधनं गतः तं देहं मुमुचुः गर्ते प्रायः साहसिकाः स्त्रियः न ज्ञातं तद्रहस्यं तु केनापि इदं तथैव च लोकैः पृष्टा वदन्ति स्म दूरं यातः प्रियोहिनः आगमिष्यति वर्षे अस्मिन् वित्तलोभविकर्षितः स्त्रीणां नैव तु विश्वासं दुष्टानां कारयेद्बुधः विश्वासे यः स्थितः मूढः स दुःखैः परिभूयते सुधामयं वचः यासां कामिनां रसवर्धनं हृदयं क्षुरदाराभं प्रियकोनामयोषितां संहृत्य वित्तं ताः याताः कुलटाः बहुभर्तृकाः दुन्दुकारी बभूव अथ महान् प्रेतः कुकर्मतः वात्यारूपधरः नित्यं धावन् दशदिशो अन्तरं शीत आतप परिक्लिष्ट
निविष्टः निराहारः पिपासितः न लेभे शरणं क्वापि हा देव इति मुहुर्वदन् कियत्कालेन गोकर्णो मृतं लोकात् अबुध्यत अनाथं तं विदित्वा एव गया श्राद्धम् अचीकरत् यस्मिन् तीर्थे तु संयाति तत्र श्राद्धम् अवर्तयत् एवं भ्रमन् स गोकर्णः स्वपुरं संयेयिवान् रात्रौ गृह अङ्गणे स्वप्तुम् आगतः अलक्षितः परैः तत्र सुप्तं स विज्ञाय दुन्दुकारी स्वबान्धवं निशीते दर्शयामास महारौद्रतरं वपुः सकृद्वेषः सकृद्हस्ति सकृच्च महिषो अभवत् सकृद् इन्द्रः सकृच्च अग्निः पुनश्च पुरुषो अभवत् वैपरीत्यम् इदं दृष्ट्वा गोकर्णः धैर्यसंयुतः अयं दुर्गतिकः कोऽपि निश्चित्य अततम् अब्रवीत् गोकर्ण उवाच कस्त्वम् उग्रतरः रात्रौ कुतो यातः दशाम् इमां किं वा प्रेतः पिशाचो वा राक्षसो असि इति शंसनः सूत उवाच एवं पृष्टस्तदा तेन रुरोध उच्चैः पुनः पुनः अशक्तः वचन उच्चारे संज्ञामात्रं चकारः ततो अञ्जलौ जलं कृत्वा गोकर्णः तम् उदैरयत् तत्सेकहतः पाप असौ प्रवक्तुम् उपचक्रमे प्रेत उवाच अहं भ्राता त्वदीयो अस्मि दुन्दुकारी इति नामतः स्वकीयेन एव दोषेण ब्रह्मत्वं नाशितं मया कर्मणो नास्ति संख्या मे महा अज्ञाने विवर्तिनः लोकानां हिंसकः सोऽहं स्त्रीभिः दुःखेन मारितः अतः प्रेतत्वमापन्नः दुर्दशां च वहाम्यहं वात आहारेण जीवामि दैवादीनफलोदयात् अहो बन्धो कृपासिन्धो भ्रातः माम् आशु मोचय गोकर्णो वचनं श्रुत्वा तस्मै वाक्यमत अब्रवीत् गोकर्ण उवाच त्वदर्थं तु गयापिण्डः मया दत्तः विना विधानतः तत्कथं नैव मुक्तो असि मम आश्चर्यम् इदं महत् गया श्राद्धात् न मुक्तिश्चेत् उपायो न अपरस्तु इह किं विधेयं मया प्रेत तत्त्वं वद सविस्तरं प्रेत उवाच गया श्राद्धशतेन अपि मुक्तिर्मे न भविष्यति उपायम् अपरं कञ्चित्त्वं विचारय साम्प्रतम् इति तद्वाक्यमाकर्ण्य गोकर्णो विस्मयं गतः शतश्राद्धैः न मुक्तिश्चेत् असाध्यं मोचनं तव इदानीं तु निजं स्थानम् आतिष्ठ प्रेत निर्भयः त्वन्मुक्तिसाधकं किञ्चित् आचरिष्ये विचार्य च दुन्दुकारी निजस्थानं तेन आदिष्टः ततो गतः गोकर्णश्चिन्तयामास तां रात्रिं न तद् अद्यगात् प्रातस्थम् आगतं दृष्ट्वा लोकाः प्रीत्या समागताः तत्सर्वं कथितं तेन यज्जातं च यथा निशि विद्वांसः योगनिष्ठाश्च ज्ञानिनः ब्रह्मवादिनः तन्मुक्तिं नैव ते पश्यन्तः शास्त्रसञ्चयान् ततः सर्वैः सूर्यवाक्यं तत् उक्तौ स्थापितं परं गोकर्णः स्तम्भनं चक्रे सूर्यवेगस्य वै तदा तुभ्यं नमो जगत्साक्षिन् ब्रूहि मे मुक्तिहेतुकं तच्छ्रुत्वा दूरतः सूर्य स्फुटम् इति अभ्यभाषत श्रीमद्भागवतात् मुक्तिः सप्ताहं वाचनं कुरु इति सूर्यवचः सर्वैः धर्मरूपं तु विश्रुतम् सर्वे अब्रुवन् प्रयत्नेन कर्तव्यं सुकरं तु इदं गोकर्णो निश्चयं कृत्वा वाचनार्थं प्रवर्तितः तत्र संश्रवणार्थाय देशग्रामात् जना ययुः पङ्गु अन्ध वृद्ध मन्दाश्च ते अपि पापक्षयाय वै समाजस्तु महान् जातः देवविस्मयकारकः यदा एव आसनम् आस्थाय गोकर्णो अकथयत् कथां स प्रेतो अपि तदा आयातः स्थानं पश्यन् इतस्ततः सप्तग्रन्थियुतं तत्र अपश्यत् कीचकम् उच्छ्रितं तन्मूलच्छिद्रम् आविश्य श्रवणार्थं स्थितो हि असौ वातरूपी स्थितिं कर्तुम् अशक्तः वंशम् आविशत् वैष्णवं ब्राह्मणं मुख्यं श्रोतारं परिकल्प्य सः
प्रथमस्कन्धतः स्पष्टम् आख्यानं धेनुजः अकरोत् दिनान्ते रक्षिता गाता तदा चित्रं बभूवः वंश एकग्रन्थिभेदः अभूत् स शब्दं पश्यतां सतां द्वितीये अह्नि तथा सायं द्वितीयग्रन्थिभेदनं तृतीये अह्नि तथा साव्यं तृतीयग्रन्थिभेदनम् एवं सप्तदिनैश्च एव सप्तग्रन्थिविभेदनं कृत्वा स द्वादशस्कन्धश्रवणात् प्रेततां जहौ दिव्यरूपधरः जातः तुलसीधाममण्डितः पीतवासा घनश्यामः मुकुटिकुण्डलान्वितः ननाम भ्रातरं सद्यः गोकर्णम् इति च अब्रवीत् त्वया अहं मोचितो बन्धो कृपया प्रेतकश्मलात् धन्या भगवति वार्ता प्रेतपीडाविनाशिनी सप्ताहो अपि तथा धन्यः कृष्णलोकफलप्रदः कम्पन्ते सर्वपापानि सप्ताहश्रवणे स्थिते अस्माकं प्रलयं सद्यः कथा च इयं करिष्यति आर्द्रं शुष्कं लघुस्थूलं वाङ्मनः कर्मभिः कृतं श्रवणं विदहेत् पापं पावकः समिदो यथा अस्मिन् वै भारते वर्षे सूरिभिः देवसंसदि अकथाश्राविणां पुंसां निष्फलं जन्म कीर्तितं किं मोहतः रक्षितेन सुपुष्टेन बलीयसाम् अध्रुवेण शरीरेण शुकशास्त्रकथां विना अस्थिस्तम्भं स्नायुबद्धं मांसशोणितले पितं चर्मावनद्धं दुर्गन्धं पात्रं मूत्रपुरीशयोः जराशोकविपाक आर्तं रोगमन्दिरमातुरं दुष्पूरं दुर्धरं दुष्टं सदोषं क्षणभङ्गुरं कृमिविड्भस्मसंज्ञातं शरीरम् इति वर्णितम् अस्थिरेण स्थिरं कर्म कुतो अयं साधयन् न हि यत्प्रातः संस्कृतं च अन्नं सायं तच्च विनश्यति तदीयरससम्पुष्टे काये खानामनित्यता सप्ताहश्रवणात् लोके प्राप्यते निकटे हरिः अतो दोषनिवृत्त्यर्थम् एतदेव हि साधनं बुद्बुदा इव तोयेषु मशका इव जन्तुषु जायन्ते मरणाय एव कथाश्रवणवर्जिताः जडस्य शुष्कवंशस्य यत्र ग्रन्थिविभेदनं चित्रं किमु तथा चित्तग्रन्थिः भेदकथाश्रवात् विद्यते हृदयग्रन्थिः छिद्यन्ते सर्वसंशयाः क्षीयन्ते च अस्य कर्माणि सप्ताहश्रवणे कृते संसारकर्दम आलेप प्रक्षालन पठीयसि कथातीर्थे स्थिते चित्ते मुक्तिरेव बुधैः स्मृता एवं ब्रुवति वै तस्मिन् विमानम् आगमत् तदा वैकुण्ठवासिभिः युक्तं प्रस्फुरद्दीप्तिमण्डलं सर्वेषां पश्यतां बेजे विमानं दुन्दुलीसुतः विमाने वैष्णवान् वीक्ष्य गोकर्णो वाक्यमब्रवीत् गोकर्ण उवाच अत्रैव बहवः सन्ति श्रोतारः मम निर्मलाः आनीतानि विमानानि न तेषां युगवत्कृतः श्रवणं समभागेन सर्वेषामिह दृश्यते फलभेदः कुतो जातः प्रब्रुवन्तु हरिप्रियाः हरिदासा ऊचुः श्रवणस्य विभेदेन फलभेदो अत्र संस्थितः श्रवणं तु कृतं सर्वैः न तथा मननं कृतं फलभेदः ततो जातः भजनादभिमानद सप्तरात्र उपोष्य एव प्रेतेन श्रवणं कृतं मननादि तथा तेन स्थिरश्चित्ते कृतं भृशम् अदृढं च हतं ज्ञानं प्रमादेन हतं श्रुतं संदिग्धः हि हतो मन्त्रः व्यग्रचित्तः हतो जपः अवैष्णवः हतो देशः हतं श्राद्धम् अपात्रकं हतं अश्रोत्रिये दानम् अनाचारं हतं कुलं विश्वासः गुरुवाक्येषु स्वस्मिन् दीनत्व भावना मनोदोषजयश्चैव कथायां निश्चला मतिः एवमादिकृतं चेत् स्यात्
तदा वै श्रवणे फलं पुनश्रव अन्ते सर्वेषां वैकुण्ठे वसतिः ध्रुवं गोकर्ण तव गोविन्दः गोलोकं दास्यति स्वयम् एवमुक्त्वा ययुः सर्वे वैकुण्ठं हरिकीर्तनाः श्रावणे मासि गोकर्णः कथाम् ऊचे तथा पुनः सप्तरात्रवतीं भूयः श्रवणं तैः कृतं पुनः कथा समाप्तौ यज्जातं श्रूयतां तच्च नारद विमानैः सह भक्तैश्च आविर्बभूवः जयशब्दा नमःशब्दाः तत्र आसन् बहवः तदा पाञ्चजन्यध्वनिं चक्रे हर्षात् तत्र स्वयं हरिः गोकर्णं तु समालिङ्ग्य अकरो स्वसदृशं हरिः श्रोतॄन् अन्यान् घनश्यामान् पीतकौशेयवाससः किरीटिनः कुण्डलिनः तथा चक्रे हरिः क्षणात् तद्ग्रामे ये स्थिता जीवाः आश्वचाण्डालजातयः विमाने स्थापिताः ते अपि गोकर्णकृपया तदा पोषिता हरिलोके ते यत्र गच्छन्ति योगिनः गोकर्णेन स गोपालः गोलोकं गोपवल्लभं कथाश्रवणतः प्रीतः निर्ययौ भक्तवत्सलः अयोध्यावासिनः पूर्वं यथा रामेण सङ्गताः तथा कृष्णेन ते नीताः गोलोकं योगिदुर्लभं यत्र सूर्यस्य सोमस्य सिद्धानां न गतिः कदा तं लोकं हि गतास्ते तु श्रीमद्भागवतश्रवात् भ्रूमो अत्र ते किं फलबृन्दम् उज्ज्वलं सप्ताहयज्ञेन कथासु सञ्जितं कृष्णेन गोकर्णकथा अक्षरः यैः पीतश्च ते गर्भगताः न भूयः वात अम्बु पर्ण अशनदेहशोषणैः तपोभिः उग्रैः चिरकालसञ्चितैः योगैश्च संयान्ति न तां गतिं वै सप्ताहगाथा श्रवणेन यान्ति याम् इतिहासम् इमं पुण्यं शाण्डिल्यो अपि मुनीश्वरः पठते चित्रकूटस्थः ब्रह्मानन्दपरिप्लुतः आख्यानमेतत्परमं पवित्रं श्रुतं सकृद्वै दहेत् अगवोघं श्राद्धे प्रयुक्तं पितृतृप्तिमावहेत् नित्यं सुपाठात् पुनर्भवं च इति श्रीमद् पद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये गोकर्णमोक्षवर्णनं नाम पञ्चमोऽध्यायः। श्रीहरये नमः। अथ षष्ठोऽध्यायः। कुमारा ऊचुः अथ ते सम्प्रवक्ष्यामः सप्ताहश्रवणे विधिं सहायैः वसुभिश्चैव प्रायः साध्यो विधिः स्मृतः दैवज्ञं तु समाहूय मुहूर्तं पृच्छ्य यत्नतः विवाहे यादृशं वित्तं तादृशं परिकल्पयेत् नभस्य अश्विनो ऊर्जौ च मार्गशीर्षः शुचिर्नभाः एते मासाः कथारम्भे श्रोतॄणां मोक्षसूचकाः मासानां विप्रहेयानि तानि त्याज्यानि सर्वथा सहायाश्च इतरे तत्र कर्तव्याः स उद्यमाश्च ये देशे देशे तथा सा इयं वार्ता प्रेष्या प्रयत्नतः भविष्यति कथा च अत्र आगन्तव्यं कुटुम्बिभिः दूरे हरिकथाः केचित् दूरे च अच्युतकीर्तनाः स्त्रियशूद्रादयो ये च तेषां बोधो यथो भवेत् देशे देशे विरक्ता ये वैष्णवाः कीर्तनोत्सुकाः तेषु एव पत्रं प्रेष्यं च तल्लेखनम् इतीरितं सतां समाजो भविता सप्तरात्रं सुदुर्लभः अपूर्वरसरूपैव कथा च अत्र भविष्यति श्रीभागवतपीयूष पानाय रसलम्पटाः भवन्तश्च तथा शीघ्रम् आयात प्रेमतत्पराः न अवकाशः कदाचित् चेत् दिनमात्रं तथापि तु सर्वथा आगमनं कार्यं क्षणो अत्रैव सुदुर्लभः आकारणं तेषां कर्तव्यं विनयेन च आगन्तुकानां सर्वेषां वासस्थानानि कल्पयेत् तीर्थे वापि वने वापि गृहे वा श्रवणं मतं विशाला वसुधा यत्र कर्तव्यं तत्कथास्थलं शोधनं मार्जनं भूमेः लेपनं धातुमण्डनं ग्रह उपस्करम् उद्धृत्य गृहकोणे निवेशयेत् अर्वाक् पञ्चाहतो यत्नात् आस्तीर्णानि
प्रमेलयेत् कर्तव्यो मण्डपः प्रोच्चैः कदलीखण्डमण्डितः फलपुष्पदलैः विधानेन विराजितः चतुर्दिक्षु ध्वज आरोपः बहु सम्पत् विराजितः ऊर्ध्वं सप्तैव लोकाश्च कल्पनीयाः सविस्तरं तेषु विप्रा विरक्ताश्च स्थापनीयाः प्रबोध्य च पूर्वं तेषाम् आसनानि कर्तव्यानि यथा उत्तरं वक्तुश्चापि तदा दिव्यम् आसनं परिकल्पयेत् उदङ्मुखः भवेद् वक्ता श्रोता वै प्राङ्मुखस्तथा प्राङ्मुखश्चेद् भवेद् वक्ता श्रोता च उदङ्मुखः तदा अथवा पूर्वदिज्ञेया पूज्य पूजकं मध्यतः श्रोतॄणाम् आगमे प्रोक्ता देशकालादिकोविदैः विरक्तः वैष्णवः विप्रः वेदशास्त्रविशुद्धिकृत् दृष्टान्तकुशलः धीरः वक्ता कार्यः अतिनिस्पृहः अनेकधर्मविभ्रान्ताः स्त्रैणाः पाखण्डवादिनः शुकशास्त्रकथा उच्चारे त्याज्याः ते यदि पण्डिताः वक्तुः पार्श्वे सहायार्थम् अन्यः स्थाप्यः तथाविधः पण्डितः संशयच्छेता लोकबोधनतत्परः वक्त्राक्षौरं प्रकर्तव्यं दिनात् अर्वाक् व्रत आप्तये अरुणोदये असौ निर्वर्त्य शौचं स्नानं समाचरेत् नित्यं संक्षेपतः कृत्वा सन्ध्याद्यं स्वं प्रयत्नतः कथा विघ्नविघाताय गणनाथं प्रपूजयेत् पितॄन् सन्तर्प्य शुद्ध्यर्थं प्रायश्चित्तं समाचरेत् मण्डलं च प्रकर्तव्यं तत्र स्थाप्यो हरिः तथा कृष्णम् उद्दिश्य मन्त्रेण चरेत् पूजाविधिं क्रमात् प्रदक्षिण नमस्कारान् पूजान्ते स्तुतिमाचरेत् संसारसागरे मग्नं दीनं मां करुणानिधे कर्म मोह गृहीत अङ्गं माम् उद्धर भवार्णवात् श्रीमद्भागवतस्यापि ततः पूजा प्रयत्नतः कर्तव्या विधिना प्रीत्या धूपदीपसमन्विता ततः सुश्रीफलं दधृत्वा नमस्कारं समाचरेत् स्तुतिः प्रसन्नचित्तेन कर्तव्या केवलं तदा श्रीमद्भागवत आख्यो अयं प्रत्यक्षः कृष्ण एव हि स्वीकृतो असि मया नाथ मुक्त्यर्थं भवसागरे मनोरथो मदीयः अयं सफलः सर्वथा त्वया निर्विघ्नेन एव कर्तव्यः दासो अहं तव केशव एवं दीनवचः प्रोच्य वक्तारं च अथ पूजयेत् सम्भूष्य वस्त्रभूषाभिः पूजान्ते तं च संस्थवेत् शुकरूप प्रबोधज्ञ सर्वशास्त्रविशारद एतत् कथा प्रकाशेन मत् अज्ञानं विनाशय तदग्रे नियमः पश्चात् कर्तव्यः श्रेयसे मुदा सप्तरात्रं यथाशक्त्या धारणीयः स एव हि वर्णं पञ्चविप्राणां कथाभङ्गनिवृत्तये कर्तव्यं तैः हरेः जाप्यं 12 अक्षरविद्यया ब्राह्मणान् वैष्णवांश्च अन्यान् तथा कीर्तनकारिणः नत्वा सम्पूज्य दत्त आज्ञः स्वयम् आसनम् आविशेत् लोकवित्त धन आघार पुत्रचिन्तां विदुष्य च कदाचित्तः शुद्धमतिः स लभेत् फलम् उत्तमम् आसूर्योदयम् आरभ्य सार्धत्रिप्रहर अन्तकं वाचनीया कथा सम्यक् धीरकण्ठं सुधीमता कथा विरामः कर्तव्यः मध्याह्ने घटिकाद्वयं तत्कथाम् अनुकार्यं वै कीर्तनं वैष्णवैः तदा मूलमन्त्रजयार्थं हि लघु आहारः सुखावहः हविष्या अनेन कर्तव्यः हि एकवारं कथार्थिना उपोष सप्तरात्रं वै शक्तिश्चेत् शृणुयात् तदा घृतपानं पयःपानं कृत्वा वै शृणुयात् सुखं फल आहारेण वा भाव्यम् एकभुक्तेन वा पुनः सुखसाध्यं भवेत् यत्तु कर्तव्यं श्रवणाय तत् भोजनं तु वरं मन्ये कथाश्रवणकारकं न उपवासो वरप्रोक्तः
कथा विघ्नकरो यदि सप्ताहव्रतिनां पुंसां नियमान् शृणु नारद विष्णुदीक्षाविहीनानां न अधिकारः कथाश्रवे ब्रह्मचर्यम् अदक्षुप्तिः पत्रावल्यां च भोजनं कथा समाप्तौ भुक्तिं च कुर्यात् नित्यं कथाव्रती द्विदलं मधुतैलं च गरिष्ठ अन्नं तथैव च भावदुष्टं पर्युषितं जह्यात् नित्यं कथाव्रती कामं क्रोधं मदं मानं मत्सरं लोभमेव च दम्भं मोहं तथा द्वेषं दूरयेत् च कथाव्रती वेदवैष्णवविप्राणां गुरुगो व्रतीनां तथा स्त्रीराज महतां निन्दां वर्जयेत् यः कथाव्रती रजस्वला अन्त्यज म्लेच्छ पतितव्रात्यकैः तथा द्विज वेदब्राह्मैः च न वदेत् यः कथाव्रती सत्यं शौचं दया मौनम् आर्जवं विनयं तथा उदारमानसं तद्वत् देवं कुर्यात् कथाव्रती दरिद्रश्च क्षयी रोगी निर्भाग्यः पापकर्मवान् अनपत्यः मोक्षकामः शृणुयात् च कथाम् इमाम् अपुष्पाकाकवन्द्या च वन्द्याया मृत अर्भका श्रवद्गर्भा च या नारी तया श्राव्या प्रयत्नतः एतेषु विधिना श्रावे तद् अक्षयतरं भवेत् अत्युत्तमा कथा दिव्या कोटियज्ञफलप्रदा एवं कृत्वा व्रतविधिम् उद्यापनम् अथ आचरेत् जन्माष्टमी व्रतम् इव कर्तव्यं फलकाङ्क्षिभिः अकिञ्चनेषु भक्तेषु प्रायः न उद्यापन आग्रहः श्रवणेन एव पूताः ते निष्कामाः वैष्णवा यतः एवं नगाः यज्ञे अस्मिन् समाप्ते श्रोतृभिः तदा पुस्तकस्य च वक्तुश्च पूजाकार्या अतिभक्तितः प्रसाद तुलसीमाला श्रोतृभ्यश्च अथ दीयतां मृदङ्गताललितं कर्तव्यं कीर्तनं ततः जयशब्दं नमःशब्दं शङ्खशब्दं च कारयेत् विप्रेभ्यो याचकेभ्यश्च वित्तम् अन्नं च दीयतां विरक्तश्चेत् भवेत् श्रोता गीतावाच्या परे अहनि गृहस्थश्चेत् तदा होमः कर्तव्यः कर्मशान्तये प्रतिश्लोकं तु जुह्यात् विधिना दशमस्य च पायसं मधुसर्पिश्च तिल अन्नादिकसंयुतम् अथवा हवनं कुर्यात् गायत्र्या सुसमाहितः तन्मयत्वात् पुराणस्य परमस्य च तत्त्वतः होम अशक्तौ बुधः हौम्यं दद्यात् तत्फलसिद्धये नानाछिद्रनिरोधार्थं न्यूनता अधिकता अनयोः दोषयोः प्रशमार्थं च पठेत् नाम सहस्रकं तेन स्यात् सफलं सर्वं नास्ति अस्मात् अधिकं यतः 12 ब्राह्मणान् पश्चात् भोजयेत् मधुपायसैः दद्यात् सुवर्णं धेनुं च व्रतपूर्णत्वहेतवे शक्तौ फलत्रयमिथं स्वर्णसिंहं विदाय च तत्र अस्य पुस्तकं स्थाप्यं लिखितं ललिताक्षरं सम्पूज्य आवहनाद्यैः तद् उपचारैः सदक्षिणं वस्त्रभूषणगन्धाद्यैः पूजिताय यथात्मने आचार्याय सुधीः दत्वा मुक्तः स्यात् भवबन्धनैः एवं कृते विधाने च सर्वपापनिवारणे फलदं स्यात् पुराणं तु श्रीमद्भागवतं शुभं धर्मकामार्थमोक्षाणां साधनं स्यात् न संशयः कुमारा ऊचुः इति ते कथितं सर्वं किं भूयः श्रोतुमिच्छसि श्रीमद्भागवतेन एव मुक्तिर्करे स्थिते सूत उवाच इत्युक्त्वा ते महात्मानः प्रोचुः भागवतीं कथां सर्वपापहरां पुण्यां भुक्तिमुक्तिप्रदायिनीं शृण्वतां सर्वभूतानां सप्ताहं नियतात्मनां यथाविधि तथो देवं तुष्टुवुः पुरुषोत्तमं तदन्ते ज्ञानवैराग्य भक्तीनां पुष्टता परा तारुण्यं परमं च अभूत् सर्वभूतमनोहरं नारदश्च कृत
कृतार्थः अभूत् सिद्धे स्वीये मनोरथे पुलकीकृत सर्वाङ्गः परम आनन्दसंवृतः। एवं कथां समाकर्ण्य नारदो भगवत्प्रियः प्रेमगद्गदया वाचा तानुवाचा कृताञ्जलिः। नारद उवाच धन्यो अस्मि अनुगृहीतो अस्मि भगवद्भिः करुणापरैः अद्य मे भगवान् लब्धः सर्वपापहरो हरिः। श्रवणं सर्वधर्मेभ्यः वरं मन्ये तपोधनाः वैकुण्ठस्थः यतः कृष्णः श्रवणात् यस्य लभ्यते। सूत उवाच एवं ब्रुवति वै तत्र नारदे वैष्णवोत्तमे परिभ्रमन् सम् आयातः शुकः योगेश्वरः तदा। तत्र आययौ 16 वार्षिकस्तदा व्यासात्मजः ज्ञानमहाब्धि चन्द्रमाः कथावसाने निजलाभपूर्णः प्रेम्णा पठन् भागवतं शनैः शनैः दृष्ट्वा सदस्याः परम उरुतेजसं सद्यः समुत्थाय ददुः महा आसनं प्रीत्या सुरर्षिः तम् अपूजयत् सुखं स्थितः अवदत् संशृणुत अमलां गिरं। श्रीशुक उवाच निगमकल्पतरोर्गलितं फलं शुकमुखाद अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिकाः भुवि भावुकाः धर्मप्रउञ्जितकैतवो अत्र परमः निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रय उन्मूलनं श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हि हृद्यवरुध्यते अत्र कृतिभिः शुश्रूषुभिः तत्क्षणात् श्रीमद्भागवतं पुराणतिलकं यद्वैष्णवानां धनं यस्मिन् पारमहंस्यमेवम् अमलं ज्ञानं परं गीयते यत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यमाविष्कृतं तच्छृण्वन् प्रपठन् विचारणपरः भक्त्या विमुच्येत् नरः। स्वर्गे सत्ये च कैलासे वैकुण्ठे नास्ति अयं रसः अतः पिबन्तु सद्भाग्याः मामा मुञ्चत कर्हिचित्। सूत उवाच एवं ब्रुवाणे सति बादरायणौ मध्ये सभायां हरिराविरासीत् प्रह्लादबलि उद्धव फाल्गुनादिभिः वृतः सुरर्षिः तम् अपूजयच्छ तान् दृष्ट्वा प्रसन्नं महदासने हरिं ते चक्रिरे कीर्तनम् अग्रतस्तथा भवः भवान्या कमलासनस्तु तत्र अगमत् कीर्तनदर्शनाय प्रह्लादः ताळधारी तरलगतितया च उद्धवः कांस्यधारी वीणाधारी सुरर्षिः स्वरकुशलतया रागकर्ता अर्जुनो अभूत् इन्द्रो अवादीत मृदङ्गं जय जय सुकराः कीर्तने ते कुमाराः यत्र अग्रे भाववक्ता स रसरचनया व्यासपुत्रः बभूव ननर्थमध्ये त्रिकमेव तत्र भक्त्यादिकानां नटवत् सुतेजसाम् अलौकिकं कीर्तनमेतद्वीक्ष्य हरिः प्रसन्नो अपि वचो अब्रवीत् तत् मत्तः वरं भाववृताद् वृणुध्वं प्रीतः कथा कीर्तनतः अस्मि साम्प्रतं श्रुत्वा इति तद्वाक्यम् अतिप्रसन्नाः प्रेमार्द्रचित्ताः हरिमूचिरे ते नगाः गातासु च सर्वभक्तैः येभिः त्वया भाव्यम् इति प्रयत्नात् मनोरथो अयं पूरणीयः तथा इति च उक्त्वा अन्तरदीयत अच्युतः ततो अनमत्तच्चरणेषु नारदः तथा शुकादीनपि तापसांश्च अतः प्रहृष्टाः परिनष्टमोहाः सर्वे ययुः पीतकथामृताः ते भक्तिः सुताभ्यां सह रक्षिता सा शास्त्रे स्वकीये अपि तदा शुकेन अतो हरिः भागवतस्य सेवनात् चित्तं समायाति हि वैष्णवानां दारिद्र्यदुःखज्वरदाहितानां मायापिशाची परिमर्दितानां संसारसिन्धौ परिपातितानां क्षेमाय वै भागवतं प्रगर्जति। शौनक उवाच शुकेन उक्तं कदा राज्ञे गोकर्णेन कदा पुनः
सुरर्षये कदा ब्राह्मैः छिन्दी मे संशयं तु इमं। सूत उवाच कृष्णनिर्गमात् 30 वर्षाधिकगते खलौ नवमीतः नभस्ये च कथारम्भं शुको अकरोत्। परीक्षितश्रवणान्ते च खलौ वर्षशतद्वये शुद्धे शुचौ नवम्यां च धेनुजः अकथयत् कथां। तस्मादपि खलौ प्राप्ते 30 वर्षगते सति ऊचुः ऊर्जे सिते पक्षे नवम्यां ब्रह्मणः सुताः। इत्येतत्ते सम् आख्यातं यत्पृष्टो अहं त्वया अनग। खलौ भागवती वार्ता भवरोगविनाशिनी कृष्णप्रियं सकलकल्मनाशनं च मुक्त्येकहेतुम् इह भक्तिविलासकारी। सन्तः कथानकम् इदं पिबत आधरेण लोके हि तीर्थपरिशीलनसेवया किम्। स्वपुरुषमभिवीक्ष्य पाशहस्तं वदति यमः किल तस्य कर्णमूले। परिहर भगवत्कथा सुमत्तान् प्रभुरहम् अन्यनृणां न वैष्णवानाम्। असारे संसारे विषसङ्ग आकुलधियः क्षणार्धं क्षेमार्थे पिबद शुकगाथा सुधाम्। किमर्थं व्यर्थं भोः व्रजत कुपते कुत्सितकथे। परीक्षित साक्षी यच्छ्रवणगत मुक्ति उक्तिकथने। रसप्रवाह संस्थेन श्रीशुकेन ईरिता कथा कण्ठे सम्बध्यते येन स वैकुण्ठप्रभुः भवेत्। इति च परमगुह्यं सर्वसिद्धान्तसिद्धिं सपदि निगदितं ते शास्त्रपुञ्जं विलोक्य। जगदि शुककथातः निर्मलं नास्ति किञ्चित् पिब परसुखहेतोः 12 स्कन्धसारम्। एतां यः नियततया शृणोति भक्त्या यश्च एनां कथयति शुद्धवैष्णवा अग्रे तौ सम्यक् विधिकरणात् फलं लभेते याथार्थ्यात् न हि भुवने किमपि असाध्यम्। इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये श्रवणविधिकथनं नाम 6ष्ठोऽध्यायः समाप्तम्। इदं श्रीमद्भागवतमाहात्म्यं हरि ओं तत्सत्। श्रीकृष्णार्पणमस्तु। श्रीहरये नमः।